अतः श्रीनारायणकवचं श्रीगणेशाय नमः। राजोवाच यया गुप्तः सहस्राक्ष सवाहान् रिपुसैनिकान् क्रीडन्नेव विनिर्जित्य त्रैलोक्या बुभुजे श्रयम्। भगवंस्तन्ममाख्याहि धर्मनारायणात्मकम् यथा तथा येन शत्रुन् येन गुप्तो जयन्मृधे। व्रतः पुरोहितस्त्वष्ट्रो महेन्द्रायनुप्रच्यते नारायणाख्यं वरमाह तदिहेकमनः शृणु। विश्वरूप उवाच दौतां कृपाणिराचम्य स पवित्र उदङ्मुख कृतस्वङ्करन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नयेदभय आगते पादयोर्जानुनोरुर्वो रुद्धरे हृदयथोरसि। मुखे शिरस्यानुपूर्व्यात् ओङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादियकारान्तम् अङ्गुल्यं कुष्ठपर्वसु। निषेत्रतय ओङ्कारं विकारमनुमूर्धनि शकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशेत्। विकारं नेत्रयोर्युज्यान् नकारं सर्वसिन्धुषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्ति भयेत् बुधः। स विसर्गं फडन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यानमं सर्वरक्षां न्यस्तङ्घ्रिपद्मः पतगेन्द्रपृष्ठे दरारिचर्मासिगदेषु चाप पाषाणदधानोष्टगुणोष्टबाहु। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादोर्गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभु पाया नरसिंहो सूरयूथपारी। विमुञ्चतो यश्च महट्टहासं दिशो विनेदुरन्यपतंश्च गर्भः। रक्षत्वसोमाध्वनि यज्ञकल्प स्वदंष्टयोनितधरो वराह। रामोद्रिकूटेशवत् विप्रवासी स लक्ष्मणो व्याधभर्ताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथ पायात् गुणेशः कपिलः कर्मबन्धनात्। सनत्कुमारोऽवतु कामदेवात् दयशीर्षा मां पथिदेवहेलनात्। देवऋषिवर्यपुरुषार्चनान्तरात् कुर्मो हरिर्मां निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्पपत्यात् द्वन्द्वात् भयात् ऋषिवो निरजितात्मा। यज्ञश्च लोकादेवता जानान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवान् प्रमोदात् बुद्धस्तु पाखण्डगणात् प्रमादात्। कल्किः कले कालमलात् प्रभातु धर्मावनायोरुकृतावतारः। मां केशवो गदया प्रातरव्यात् गोविन्द आसङ्गमात्तवेणुः। नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुरिन्द्रपाणिः। देवोपराणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम्। दोषी ऋषिकेश उतार्तरात्रे निशीत एकोऽवतु पद्मनाभ। श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशो श्रीधरो जनार्दन। दामोदरो व्याधुनुसन्ध्यं प्रभाते
विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि ब्रह्मत्समन्तात् भगवत्प्रयुक्तं दन्तक्तिदन्तक्त्यरिसैन्यमाशु कक्षं यथा वात्सको हुताशः गदेशनिस्पर्शनिस्फुलिङ्गे निष्पिण्डे निष्पिण्ड्यजित्प्रयासी कुष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारिन् त्वं यातु दानप्रमत्प्रीतमत्रन् पिशाच विप्रग्रहवोरदृष्टिन् धरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारा शिवरारिसैन्यम् ईश प्रयुक्तो मम छन्दि चक्षुंसि चर्मचन्द्रछादय द्विषामगो नाम हरपापचक्षुषां यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दष्टिभ्यो भूतेर्भयोऽप्य एव वा सर्वाण्येतानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु सञ्चयं सद्यो येन श्रेयप्रतीपकाः गरुडो भगवान् स्तोपश्छन्दोमय प्रभु रक्षत्वशेषकृच्छेभ्यो विश्वक्सेन स्वनामभिः सर्वापद्भ्यो हरिर्नाम रूपयानायुधानि न बुद्धीन्द्रियमनः प्राणान् पान्तु पार्षद्भूषणः यथा हि भगवानेव वस्तुतः सदसच्च यत् सत्येनानेन नः सर्वे यन्तु नाशम् उपद्रवा यथैकात्मयानुभावानां विकल्परहितः स्वयं भूषणायुद्धलिङ्गाख्या धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरि पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वग विदिक्षु दिक्षुर्वमथः समन्तात् अन्तर्बहिः भगवान् नारसिंह प्रहाप्रयन् लोकभयन् स्वनेन स्वतेजसा ग्रसत् समस्ततेजः मग्गवन्निद्मख्यातं वर्मनारायणात्मकं विजेष्यस्यञ्जसा येन दञ्चितो सूर्योत्पान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदावसंस्पृशेत सद्य साध्वसाथ स विमुच्यते न कुतश्चित् भयं तस्य विद्यं तर्यतो भवेत् राजदस्युग्रहादिभ्यो व्यग्रादिभ्यश्च कर्हि चेत् इमं विद्यं पुरा कश्चित् कौशिको धारयन् द्विज योगधारणया स्वङ्ग जहोसो मरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्थिरभिर्व्रतो यत्र द्विजक्षय गगनान्यपतत्सद्य स विमानो वक्षिरः स बालखिल्यवचनात् स्थिन्यादाय विस्मितः प्राच्यप्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धार्यति चाद्रत तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छत्क्रतु त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृथेसुरान् इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारायणवरं कथनं नामाष्टमोऽध्यायः सम्पूर्णम्। ॐ शान्तिः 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 शान्तिः।